श्रीप्रदोषपूजा दर्शनफलवर्णन सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव
तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम् शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणैव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम् शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु
सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते। एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा। दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा। नीचान्नभक्षणेनैव वयो नीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं। तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं। रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणैव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो
वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया
बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे देवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः
सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मंत्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिंगं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिंगं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणैव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिंगार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिंगं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मंत्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिंगं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिंगं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत्
शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्न समाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं
शिवार्चनेनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं। सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं। तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः। तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव। अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्। शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह। प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु। सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते। एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं। तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं। कृतं पापेन नीतानि दिनानि खलु सर्वदा। दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा। न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा। नीचान्नभक्षणेनैव वयोनीतं त्वया खलु। मद्यपाङ्गनया साकं बहुकालमवस्थितं। तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं। रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया। बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके। न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे। दीपप्रदानवार्ता तु दूरतस्तव सर्वथा। न सोमवासरे भुक्तं नियमान्निशिषादरं। शाम्भवः सह संलापो न त्वया कृत एव हि। पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया। रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः। एतादृशेन दुष्टेन प्रदोषे दैवयोगतः। शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता। शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा। आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत्। शिवाचारविहीनानां नरकात् निर्गमा कथम्। पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः। जन्मोत्तरमुवा सततं शिवमर्चय सादरं। जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं। तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं। शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं। सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं। तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवीदृशी मतिर्युक्ता न सन्देहः।
तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं सायङ्काले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूततं तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायङ्काले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं
सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्टो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादितः पुत्राः कन्यकाश्च दुरात्मनां त्रिपुण्डधारणं तावन् कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिषादरं शाम्भवः सह संलापो न त्वया कृत एव हि पुण्यः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे दैवयोगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकाद्घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनम्।